श्री योगेश्वरी कवचम श्री गणेशाय नमः श्री सरस्वत्यै नमः श्री देव्युवाच भगवन् सर्वमाख्यातं मन्त्रतन्त्रादिकं त्वया योगिन्याः कवचं देव न कुत्रापि प्रकाशितं श्रोतुम् इच्छामि यत्नेन कृपापात्रं तवास्म्यहम् कथयस्व महादेव यद्यहं प्राणवल्लभा ईश्वर उवाच शृणु देवी महाविद्यां सर्वदेवर्षिपूजितां यस्याः कटाक्षमात्रेण त्रैलोक्यविजयी हरिः सृष्टिं वितनुते ब्रह्मा संहर्ताहं तथैव च यस्याः स्मरणमात्रेण देवाः देवत्वमाप्नुयुः रहस्यं शृणु वक्ष्यामि योगिन्याः प्राणवल्लभे त्रैलोक्यसुन्दरं नामं कवचं मन्त्रविग्रहम् श्रीयोगेश्वरि कवचमन्त्रस्य महादेव ऋषिः अनुष्ठुप्छन्दः श्रीयोगेश्वरी देवता ऐं बीजं ह्रीं शक्तिः श्रीं कीलकम् श्रीयोगेश्वरि प्रसादप्रीत्यर्थे जपे विनियोगः अथ न्यासः महादेव ऋषये नमः शिरसि अनुष्टुप छन्दसे नमः मुखे श्रीयोगेश्वरि देवतायै नमः हृदये ऐं बीजाय नमः दक्षिणस्तने ह्रीं शक्तये नमः वामस्तने श्रीकीलकाय नमः नाभौ ऐं अङ्गुष्ठाभ्यां नमः हृदयाय नमः ह्रीं तर्जनीभ्यां नमः शिरसे स्वाहा श्रीं मध्यमाभ्यां नमः शिखायै वषट् ऐं अनामिकाभ्यां नमः कवचाय हुं ह्रीं कनिष्ठिकाभ्यां नमः नेत्रत्रयाय वौषट् श्रीं करतलकरपृष्ठाभ्यां नमः अस्त्राय फट् अथ ध्यानम् खड्गं पात्रं च मुसलं लाङ्गलं च बिभर्ति सा आख्याता रक्तचामुण्डा देवी योगेश्वरीति च इति ध्यानम् मानसोपचारैः सम्पूज्य लं पृथिव्यात्मकं श्रीयोगेश्वरि देवतायै नमः गन्धं परिकल्पयामि हम आकाशात्मकं श्रीयोगेश्वरि देवतायै नमः पुष्पं परिकल्पयामि यं वाय्यवात्मकं श्रीयोगेश्वरि देवतायै नमः धूपं परिकल्पयामि रं तेजात्मकं श्रीयोगेश्वरि देवतायै नमः दीपं परिकल्पयामि वम अमृतात्मकं श्रीयोगेश्वरि देवतायै नमः नैवेद्यं परिकल्पयामि सं सर्वात्मकं श्रीयोगेश्वरि देवतायै नमः ताम्बूलादि सर्वोपचारान् परिकल्पयामि अथ कवचम् शिरो मे शाङ्करी पातु मूर्ध्नि नारायणी तथा ऐं बीजं बालदेशे च ह्रीं बीजं दक्षिणनेत्रकं श्रीं बीजं वामनेत्रे च दक्षिणश्रोत्रे परा स्मृता वामश्रोत्रे नारसिंही नासामूलं च खड्गिनी नासिकां मानिनी पातु मुखं मे वतु चाम्बिका कपोलौ भूतसंहारी चीबुकं भ्रामरी तथा कण्ठं मे चण्डिका पातु हृदयं विन्ध्यवासिनी उदरे गिरिजा पातु नाभिं मे वतु भोगिनी शुम्भिनी पृष्ठदेशे तु स्कन्धयो शूलधारिणी हस्तयो योगिनी रक्षेत् कम्बुकण्ठी गलं तथा कट्यां च सुन्दरी रक्षेत् गुह्यं गुह्येश्वरी तथा पुञ्जिका पातु मे मेढ्र्यं वायुदेशं च शाम्भवी भद्रकाली पातु चोरु जान्वो मे वतु कालिका जङ्घे पातु महाभीमा गुल्फावतु शूलिनी पादयो श्रीधरी रक्षेत् सर्वाङ्गे वतु भोगिनी
रक्तमज्जावसामांसान् न्यस्ति मेदांसि भैरवी चामुण्डा चैव वाराही कौमारी वैष्णवी तथा माहेश्वरी च सर्वाद्या जयश्री मङ्गला तथा रक्षतु चायुधै दिक्षु मां विदिक्षु यथा तथा इतीदं कवचं दिव्यं षण्मासात् सर्वसिद्धिदम् स्मरणात् कवचस्यास्य जयः सर्वत्र जायते राजद्वारे श्मशाने च भूतप्रेताभिचारके बन्धने च महादुःखे जपेत् शत्रुसमागमे प्रयोगं चाभिचारं च यो नरः कर्तुमिच्छति आयुताश्च भवेत् सिद्धि पठनात् कवचस्य तु सर्वत्र लभते कीर्ति श्रीमान् भवति धार्मिकः भूर्जे विलिख्य कवचं गुटिकायस्तु धारयन् मन्त्रसिद्धिम् अवाप्नोति योगेश्वर्यः प्रसादतः पुत्रवान् धनवान् श्रीमान् नानाविद्यानिधिर्भवेत् अष्टोत्तरशतं जप्त्वा पुरश्चरणमस्य वै सिद्ध्यर्थं सर्वदा कुर्यात् योगिनी प्रीतिभाक् भवेत् ब्रह्मास्त्रादीनि शाम्यन्ति तत्गात्र स्पर्शनात् ततः इदं कवचं ज्ञात्वा योगिनी भजते नरः शतलक्षं जपेत्वापि तस्य विद्या न सिद्ध्यति इति श्रीरुद्रयामले भूरूपाष्टकप्रस्तावे ईश्वरपार्वतीसंवादे योगेश्वरि कवचं सम्पूर्णम्।